व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः यथा भवन्तः जानन्ति यत् साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः प्रचलति। अद्य नगोष्वान् साववर्णराङ् कृङ् कृद्भ्यः तित्स्वरितम् इति सूत्रद्वयस्य व्याख्यानं जायमानं विद्यते। पूर्वं सूत्रं वर्तते न गोष्वान् साववर्णराणं कृङ् कृद्भ्यः इति सूत्रविषये काशिकायां कीदृशः विचारः इति तावत् पूर्वं विचार्यते। काशिकाकारः एतस्य सूत्रस्य विषये कथयति यत् गो श्वन् साववर्ण साववर्ण एतस्य तात्पर्यं भवति सुप्रथमैकवचने यत् अवर्णान्तं तादृशं पदम्। राड अंग कृङ् कृत् इत्येतेभ्यः शब्देभ्यः यदुक्तं तन्न भवति। यदुक्तं तन्न भवति किम् उक्तं यत् तन्न भवति तो पूर्वम् उपोत्तमम् उदात्तं भवति इति विभाषा भाषायाम् एवं झल्युपोत्तमम् इत्यादि सूत्रेषु कथितं वर्तते। तो तन्न भवति अर्थात उपोत्तमम् उदात्तं न भवति। एवं अत्र अथ च अत्र इतः पूर्वम् एकम् अपरम् अपि सूत्रम् आगतम् आसीत्। तत् सूत्रं वर्तते सावेकाच तृतीयादिर्विभक्ति। यह एकाच वर्तते तस्मात् परा या तृतीयादि विभक्ति सा उदात्ता भवति। सामान्येन याः विभक्तयः ताः सर्वा अपि तत्र सुविभक्तयः ताश्च अनुदात्तौ सुप्पितौ इति सूत्रेण अनुदात्ताः भवन्ति। किन्तु सावेकाच तृतीयादि विभक्ति इति सूत्रं यः एकाच वर्तते तस्य अत्र किं भवति एकाचः तृतीय एकाचः पराः याः तृतीयादि विभक्तिः सा तत्र उदात्ताः भवन्ति। तस्यैव उदात्तत्वस्य प्रतिषेधः अनेन सूत्रेण क्रियते। तो अत्र यथा गो इति शब्दः एकाच वर्तते श्वन इति शब्दः एकाच वर्तते एवमेव सु इति विभक्तौ परे यः प्रथमैकवचने अवर्णान्तः भवति एतेषां समेषाम् उदाहरणम् अग्रे वर्तते। तो एतेषां तत्र प्रातिपदिकानां तत्र यत् स्वरूपं वर्तते तेभ्यः प्रातिपदिकेभ्यः परा या तृतीयादि विभक्ति सा उदात्ता भवति। स उदात्ता न भवति अनेन सूत्रेण तस्य निषेधः क्रियते। यदा अत्र गवा गव इति गो इति शब्दः वर्तते सः एकाच अस्ति इति कृत्वा तस्य गवा गवे इत्यत्र या टा विभक्तिः ङे विभक्तिः तत्र अत्र या आ इति ए इति सः उदात्तः न भवति। तेन अनुदात्तोऽसि तेन अनुदात्तः भवति। एवं गोभ्याम् इत्यत्रापि बोध्यम्। सावेकाच तृतीयादि विभक्ति इति प्राप्तिः प्रतिषिद्धिः इति तात्पर्यम् एतस्य वर्तते। सुगुणा सुगवे सुगुभ्याम् अत्रापि भवति। यतोहि अत्र
सुगुण तत्र सुगुणा सुष्ठा गौः शोभना गौः यस्य स सुगुः अत्र गोस्त्रे उपसर्जने ह्रस्वः भवति अनत्र तत्र एतस्य अत्र अंतो दाता दुत्तरपदात् इत्यस्य प्राप्तिरासीत् तत्प्रबाध्य अनेन प्रवर्तते इत्यर्थः अत्रापि गो शब्दस्य सत्त्वात् श्वन इत्यस्य शुना सुने श्वभ्याम इत्यत्र परम शुना परम शुने परम श्वभ्याम इत्यत्र सर्वत्र भवति पूर्वते प्राप्तिः अत्र विवर्तते यह सुविभक्तौ परे अवर्णः भवति सुविभक्ति इति परे अवर्णः कः भवति यत् शब्दः यः यौ ये सः तौ ते एवमेव तत्र एते शब्दाः एवं भूताः स्याः त्यौ ते एते शब्दाः प्रथमैकवचने अवर्णान्ताः भवन्ति किन्तु अन्यत्र अवर्णान्ताः न भवन्ति यथा तत्र भ्यस् विभक्तौ परे अत्र एत्वं भवति बहुवचने झल्लेति सूत्रेण तेन येभ्यः तेभ्यः केभ्यः इत्यत्र फलतः अत्र सुविभक्तौ परे अवर्णान्तत्वात् एतेभ्यः शब्देभ्यः अपि परा या तृतीयादि विभक्ति सा या उदात्ता प्राप्ता आसीत् सा अन्य निषिध्यते अतः अत्रापि सा विभक्ति अनुदात्ता भवति एवं राट् शब्दः राजति इति क्विबन्तः राजते इति राट् राजविदितौ धातोः क्वि प्रत्यये करे क्वि प्रत्यये सति तत्र राट् इति शब्दः भवति तस्मादपि राट् शब्दात् या तृतीयादि विभक्ति सा उदात्ता भवति उदात्ता न भवति अनेन निषिध्यते तेन राजा परम राजः इत्यत्रापि तथैव बोध्यम् परम राजः इत्यत्र शः तत्र ngस् विभक्तिः वर्तते ngस् ngस् इति विभक्तिः अंग इत्यत्र अंग इति अंचति इति क्विबन्तः अंचति इति अंग अंग इति अंचु तत्र अंच पूजायां धातोः अत्र क्विपि सति अंग इति रूपं वर्तते तत्र अंग अंचतौ अंचतः इति भवति अत्र तस्य सनकारस्य ग्रहणं विषयावधारणार्थम् अत्र सनकारकस्य अर्थात् अंग इत्यस्य ग्रहणं कथं वर्तते तद्विषये उच्यते सनकारकस्य ग्रहणं विषयावधारणार्थं विषयस्य अवधारणार्थं निश्चयार्थं यत्र अस्य न लोपः नास्ति तत्र प्रतिषेधो यथा स्यात् यत्र यस्य न लोपः नास्ति तत्र प्रतिषेधो यथा स्यात् यत्र नकारस्य लोपः तत्र प्रतिषेधः न भवेत् इति कृत्वा तथा उच्यते तेन किम् आयातं यतोहि अंच धातुः द्विविधः वर्तते एकः अंच पूजायाम् एकः अंच गत्या तत्र गत्याद्यर्थे अपि वर्तते अतः नाञ्चे पूजायाम् इति तत्र न लोपः प्रतिषिध्यते तस्यैव अत्र ग्रहणम् अर्थात् पूजार्थकस्य अंच धातुः अत्र ग्रहणं भवति तेन प्राञ्चा प्राङ्भ्याम् इत्यत्र या विभक्तिः सा तत्र या उदात्तता अत्र प्राप्ता आसीत् तस्य निषेधः अनेन क्रियते न लोप विषये तु भवत्येव विभक्तेः उदात्तत्वं यथा प्राचा प्राचे प्राग्भ्याम् अत्र यतोहि अत्र यः अंच धातुः सः अत्र पूजायां न वर्तते गत्यादि अर्थे वर्तते अतः अत्र नकारस्य लोपः भवति तेन नकारस्य लोपे सति अत्र प्राचा प्राग्भ्यां प्राग्भिः प्राचे प्राग्भ्यां प्राग्भ्यः इत्यादिषु स्थलेषु तत्र विभक्तिः उदात्ता भवति क्रुङ् धातुः अत्र क्रुञ्च इति धातुः वर्तते क्रुञ्च धातोः क्विन् प्रत्यये कृते सति क्रुङ् क्रुञ्चौ क्रुञ्चः इति रूपं चलति अत्रापि क्रुङ् धातुः यः वर्तते तस्मात् विहिता या तृतीयादि विभक्ति सा या उदात्ता प्राप्ता आसीत् सा निषिध्यते तेन अनुदात्तौ सुप्रितौ तेन तस्य अनुदात्तता भवति तेन क्रुञ्चा परम क्रुञ्चा इति प्रयोगद्वयम् अत्र दत्तं वर्तते कृत शब्दः कृत शब्दः अत्र कृत इति कृदन्त शब्दः नैव गृह्यते कृत इत्यनेन कृत शब्दः एव गृह्यते करोति इति कृतिः इति अत्र कृतिः इति भवति करोति इति कृत इत्यपि भवति क्युप् प्रत्ययान्ते क्युप् प्रत्यये सति करोति इति कृति इति भवति तेन प्रत्यये कृतिः इति भवति क्युप् प्रत्यये सति अत्र ह्रस्वस्य प्रीति कृतुक् इति सूत्रेण तुगागमे कृत इति रूपं निषोध्यते तेन कृता परम कृता इत्यादौ अत्र टा विभक्तेः
प्राप्ता या उदात्तता सा अने निषिध्यते तेन अनुदात्तता भवति। तो एवं सम्यक विचारम अत्र कृतवान् काशिकाकारः एतस्मिन् सूत्रे। अधुना वयं भाष्यग्रन्थं पश्यामः। भाष्यकारः एतस्मिन् विषये किं वदति। भाष्यकारः तत्र साववर्ण इति विषये अत्र विचारयति। सौ इति किमिदं प्रथमैकवचनस्य ग्रहणम् आहोषित सप्तमी बहुवचनस्य ग्रहणम्। यतो हि साववर्ण इत्यत्र केवलं सौ इति लिखितं वर्तते। तो सौ इति रूपं प्रथमैकवचनस्य सु इत्यस्यापि भवति सप्तम्याम्। एवं सुप इत्यत्र यतो हि पकार सहित संज्ञा भवति फलतः सु इत्येव अवशिष्यते तस्यापि सौ इति रूपं भवति सप्तम्येकवचने। तर्हि अत्र कस्य ग्रहणं भवेत्। प्रथमा विभक्तेः सु इत्यस्य वा सप्तमी बहुवचनस्य सु इत्यस्य वा कस्य ग्रहणं स्यात् इति धिया अत्र प्रश्नः। तो यत्र कोटिद्वयावगाहि ज्ञानं भवति तत्रैव संशयः उत्पद्यते। अत्र प्रश्नः यः जातः तस्य उपरि प्रश्नः भवति। भाष्यकारेण प्रश्नः क्रियते कुतः सन्देहः। अयं सन्देहः कथम् आपतितः। भवतूनां कस्यापि ग्रहणं भवेन्नाम अथवा उभयोर्वा ग्रहणं स्यात् का हानिः इति अत्र कश्चन स्वरूपम् आयाति। तदा उच्यते समानो निर्देशः। अत्र निर्देशः यः वर्तते तेन निर्देशेन सप्तमी बहुवचनस्यापि ग्रहणं कर्तुं शक्यते प्रथमैकवचनस्यापि ग्रहणं कर्तुं शक्यते। तदा उच्यते पुरस्तादेश निर्णयः। एष निर्णयः पुरस्तात् एव कृतः वर्तते। किमिति सप्तमी बहुवचनस्य ग्रहणम्। तो सप्तमी बहुवचनस्य ग्रहणम् अत्र कुत्र निर्णयः कृतः वर्तते पुरस्तात् इत्येव प्रश्नः भवति। तो सावेकाचस्तृतीयादिर्विभक्तौ इति सूत्रे सौ इत्यनेन सप्तमी बहुवचनस्य ग्रहणं पूर्वं कृतम् आसीत्। यतो हि तत्र भाष्यकारः तस्य सूत्रस्य विषये यदा विचारं करोति स्म तत्रापि एतादृशः एव विचारः समागतः। सौ इति किमिदं प्रथमैकवचनस्य आहुः सप्तमी बहुवचनस्य कुतः सन्देहः समाननिर्देशः। तत्र भाष्यकारः कथितवान् सप्तमी बहुवचनस्य ग्रहणम्। तो अयं तत्र निर्णयः पूर्वं कृतः सावेकाचस्तृतीयादिर्विभक्तौ इति सूत्रे। तेन तम एव निर्णयं मत्वा अत्रापि सौ इति पदेन सप्तमी बहुवचनस्य ग्रहणं करणीयम् इति एका बुद्धिर्भवति। पुरस्तादेश निर्णयः सप्तमी बहुवचनस्य ग्रहणं यहापि तदेव भवितुमर्हति। भाष्यकारः विचारेण कथयति यदि सप्तमी बहुवचनस्य ग्रहणं ताभ्यां ब्राह्मणाभ्यां याभ्यां ब्राह्मणाभ्याम् अत्र न प्राप्नोति। ताभ्यां ब्राह्मणाभ्यां याभ्यां ब्राह्मणाभ्याम् अत्र न प्राप्नोति। कथं न प्राप्नोति। यतो हि अत्र सप्तमी बहुवचने तत्र तेषु येषु एवं तस्य स्वरूपं भवति। किमायातमनेन तात्पर्यं भवति तस्य वर्णान्तरत्वम् आयाति। सप्तमी बहुवचने तेषु इति अत्र अवर्णान्तत्वाभावः अवर्णान्तत्वं नास्ति वर्णान्तरत्वं तत्र गच्छति इति कृत्वा तथा न कर्तुं शक्यते। अत्र ग्रहणं न स्यात् याभ्यां ताभ्याम् इत्यादौ।
उच्यते विधिरप्यत्र न सिद्ध्यति। विधि अत्र न सिद्ध्यति। किं कारणं? न हि एतद् भवति यत् सौ रूपम्। एतद् न भवति यत् सौ यत् रूपम्। तर्हि किं भवति? इदं तर्हि तेभ्यः ब्राह्मणेभ्यः येभ्यः ब्राह्मणेभ्यः अत्र न सिद्ध्येत। विधिश्च सिद्धो भवति, प्रतिषेधस्तु न प्राप्नोति। अर्थात तेषु सप्तमी बहुवचने यद एकारान्तं रूपं न तस्मात् परा तृतीयादिर्विभक्तिः इति कृत्वा अत्र विधिः न सिद्धा भवितुमर्हति। एवं अत्र यतोहि सौ परे यः अवर्णः इति उक्तं वर्तते, तो सप्तमी बहुवचने सु इति परे यत् शब्दः, तत् शब्दः, त्यत् शब्दः एते समेऽपि शब्दाः तत्र अवर्णान्ताः न भवन्ति। इति कृत्वा अत्र सप्तमी बहुवचनस्य ग्रहणं न भवितुमर्हेत्, अपि तु प्रथमैकवचनस्यैव अत्र ग्रहणं करणीयम् इति अनेन आयातम्। अतएव अत्र भाष्यकारः कथयति यत् इदं तर्हि तेभ्यः ब्राह्मणेभ्यः येभ्यः ब्राह्मणेभ्यः विधिश्च सिद्धा भवति, प्रतिषेधस्तु न प्राप्नो। विधिः अत्र सिद्धः स्यात्, अत्र प्रतिषेधः न स्यात्। विधि अर्थ स्यात् इत्यस्य किं तात्पर्यम्? विधि स्यात् इत्यस्य तात्पर्यं भवति सावेकाच तृतीयादिर्विभक्तिः अनेन उदात्तता तु स्यात्, उदात्तस्य प्रतिषेधः न स्यात् इति तात्पर्यम् इति एवं तात्पर्यं वर्तते तस्य। तदा उच्यते अस्ति पुनः सप्तमी बहुवचनस्य ग्रहणे किंचित् इष्टं संगृहीतं भवति आहुषित दोषान्तमेव। तात्पर्यं किमस्ति एतस्य वाक्यस्य? भाष्यकारः पृच्छति सप्तमी बहुवचनस्य ग्रहणं यदा अस्माभिः क्रियते तदा किमपि इष्टम् उदाहरणं सिद्धं भवति, आहुषित सर्वत्र दोषाः एव भवन्ति। तदा उच्यते अस्तीत्याह भवति कुत्र? स्त्रीलिंगे। इह याभ्यः ब्राह्मणीभ्यः ताभ्यः ब्राह्मणीभ्यः अत्र विधिश्च सिद्धा भवति, प्रतिषेधश्च। यतोहि यासु तासु अत्र अवर्णान्तत्वं भवति सप्तमी बहुवचनेपि। याः तत्र यत् तत् एवं किं शब्दः वर्तते तत्रापि कासु इति भवति। तो सप्तमी बहुवचनेपि एतेषाम् एकाच्त्वं वर्तते, अवर्णान्तत्वम् अपि वर्तते। फलतः याभ्यः ब्राह्मणीभ्यः ताभ्यः ब्राह्मणीभ्यः अत्र विधिः अपि स्यात्, प्रतिषेधश्च अपि स्यात्। अतः वर्णान्तात् तथा भवितुं शक्यते। एवं रीत्या तत्रापि उदाहरणानि प्राप्नुवन्ति, किन्तु समेषामपि उदाहरणानां साधुत्वं नैव भवितुमर्हति सप्तमी बहुवचनस्य ग्रहणे इति धिया भाष्यकारः कथयति। अस्ति पुनः अत्र तत्र अस्तु तर्हि प्रथमैकवचनस्य ग्रहणं, प्रथमैकवचनस्यैव ग्रहणं भवति। यदि प्रथमैकवचनस्य ग्रहणं स्यात् तर्हि तेन इति स्वरः पुंसि न सिद्ध्यति। यतोहि तेन इति तु एकारान्तः भवति। कथमत्र अवर्णान्तत्वाभावात् तत्र स्वरः न स्यात्, अर्थात् स्वरस्य निषेधः न स्यात्। तदा उच्यते न च अवश्यं पुंसेव स्त्रियां पुंसि नपुंसके च तेन ब्राह्मणेन तया ब्राह्मण्या तेन कुण्डेन एते सर्वेषु स्थलेषु अत्र अकारान्तत्वं नास्ति, अवर्णान्तत्वं नास्ति। अतः एतेषु स्थलेषु कथं कार्यं भवितुमर्हेत्? तदा उच्यते भवतु नाम भवतः कथनं वर्तते। यदि प्रथमैकवचनस्य ग्रहणं भवति तर्हि तेन इति स्वरः पुंसि न सिद्ध्यति। न च अवश्यं पुंसेव स्त्रियां पुंसि नपुंसके च कुत्रापि न सिद्ध्यति। यतोहि तेन ब्राह्मणेन इति तत्र तया ब्राह्मण्या तेन कुण्डेन अत्र सर्वत्रापि तृतीया विभक्तौ अत्र तृतीया अर्थात् तृतीय टा विभक्ति विषये
अत्र अकारान्तत्वं कुत्रापि नास्ति तेन इत्यत्र एकारान्तत्वं तया इत्यत्र एकारान्तत्वं तेन इत्यत्रापि एकारान्तत्वं वर्तते। तदा उच्यते सप्तमी बहुवचनस्यापि ग्रहणे एष दोषः। अयं दोषः सप्तमी बहुवचनस्यापि ग्रहणे भवति। क्यों? यतोहि तत्र तेषु इति पुल्लिंगे नपुंसकलिंगे उभयत्र एवमेव अवर्णान्तत्वं न भवति। तासु स्त्रियां यद्यपि अवर्णान्तत्वं तथापि तया इत्यत्र रूपान्तरयुक्तात् परा तृतीया प्रतिषेधः न प्राप्नोति। तर्हि किं करणीयम् अत्र? उच्यते तस्मात् उभाभ्याम प्रतिषेधे यत् तदोश्च ग्रहणं कर्तव्यम्। अत्र प्रतिषेध विषये यत् तदोः अत्र ग्रहणं करणीयम्। यतोहि तत्रापि दोषः प्राप्यते। तद्वर्णाय पृथक्तया अनयोः किं नाम यत् तत् किम् एतेषां समेषां ग्रहणं करणीयं स्यात्। अनेन वक्तुं शक्यते यत् तदोः इति यद् भाष्यकारस्य उक्तिः वर्तते तत् उपलक्षणं वर्तते स्वबोधकत्वे सति स्वेतरबोधकत्वम्। अनया रीत्या तत्र किं शब्दस्य एवमेव तत्र तत् शब्दस्यापि ग्रहणं यत् तत्र यत् तत् इनयोः ग्रहणं तत्र कृतं वर्तते। त्यद् इति शब्दस्य किमिति शब्दस्यापि उपलक्षणता वक्तुं शक्यते। अनेन सूच्यते। अत्र तेन कीदृशं स्वरूपं स्यात् सूत्रस्य? तदा उच्यते न गोष्वान् साववर्ण राडं कृं कृद्भ्यः यत् तदोश्च इति सूत्रस्य रूपं भवति। अत्र कैयटः किञ्चित् विचारयति। सः कथयति तस्मादिति प्रतीकमादाय तस्मात् उभाभ्याम प्रतिषेधो यत् तदोश्च ग्रहणं कर्तव्यम् इति प्रतीकमादाय कैयटः किञ्चित् वक्ति। सः कथयति प्रथमैकवचनस्य तु इह ग्रहणम् इति निर्णयः तेन वृक्षवान् इत्यादौ अपि मतुपः उदात्तत्व प्रतिषेधः भवति। सप्तमी बहुवचने तु अवर्णान्तता वृक्षादयो न भवन्ति इति मतुपः उदात्त निषेधः न स्यात्। तेनिति यद् उपन्यस्तं प्राप्तस्तत्र कथं स्वरः एकारान्तं यदेकासौ तस्मात् अत्र परो नटा न चाद् गुणे कृते प्रातिर्निषेधादुपयाश्रये विधावन्तादिवत्वस्य चिन्त्यं तस्मात् इदं बुधैः। तो एषा कारिका अत्र उपात्ता वर्तते। अर्थात् तेन इत्यादयोः यदुपस्थितं तत्र स्वरः कथं प्राप्नुयात्? यतोहि तत्र एकाच् तु वर्तते सौ किन्तु एकारान्तता तत्र वर्तते। तस्मात् परः अत्रष्टा न भवति। आद्गुणे कृते प्राप्ते निषेधात् उभयाश्रये विधौ अपि अन्तादिभावस्य चिन्त्यं तस्मात् इदं बुधैः। अर्थात् तत्र सु इति प्रथमान्तस्य प्रथमाविभक्तेः ग्रहणम् अत्र करणीयम्। अनेन निर्णयः सिद्ध्यति। तेन किम् आयाति? तेन इदम् आयाति यत् प्रथमैकवचने अवर्णान्तरता यस्य वर्तते तत्र तत् शब्दस्यापि अवर्णान्तता वर्तते। यत् शब्दस्य अवर्णान्तता वर्तते प्रथमैकवचने एवमेव सर्वत्र वर्तते। यद्यपि नपुंसकलिङ्गे तादृशं स्वरूपं तत्र न भवति। यतोहि तत्र तत्तेतानि यत्तेतानि यद् ये यानि एवं रूपेण तत्र स्वरूपं भवति। तथापि पुल्लिङ्गे स्त्रीलिङ्गे च सुप्रथमैकवचने अत्र तस्य अवर्णान्तता वर्तते इति कृत्वा तस्य ग्रहणं भवति। अनेन सिद्ध्यति। अस्तु तावत् अपरं सूत्रं वर्तते तित्स्वरितम्। तित्स्वरितम् इति सूत्रविषये अत्र काशिकाकारः एतस्य व्याख्यानं करोति। कथयति तित्स्वरितं भवति। तित् इत्यस्य किं तात्पर्यं? तकारः इत् संज्ञकः यस्य प्रत्ययस्य सः प्रत्ययः स्वरितः भवति तात्पर्यं वर्तते। अत्र सन्नन्ताद् यत् चिकीर्ष्यां जिहीर्ष्याम् अत्र चिकीर्षा इति शब्दः जिहीर्षा इति शब्दः तस्मात् यत् प्रत्ययः भवति। तो यत् प्रत्यय कृते सति
अत्र चिकीर्षं जिहीर्षम् इति जायते। एतत् उदाहरणम् अत्र उपात्तं वर्तते। अत्र चिकीर्षा इति शब्दात् जिहीर्षा इति शब्दात् चिकीर्ष इति धातोः अथवा जिहीर्षित् धातोः अत्र यदा यत् प्रत्ययः क्रियते अतो लोपः इति सूत्रेण अकारस्य लोपे वर्णसम्मेलने सति चिकीर्षं जिहीर्षम् इति रूपम् अत्र सिद्ध्यति। अत्र एतस्य स्वरूपविषये अत्रोच्यते। एवमेव तित् प्रत्ययस्य रिहलो ऋण्यत् इत्यपि उदाहृतम् अत्र वर्तते कार्यं हार्यम्। अत्र यद्यपि प्रत्ययः द्युदात्तः इति रीत्या तत् प्रत्ययः उदात्तः प्राप्तः आसीत्, किन्तु एतत् सूत्रं प्रवाद्य अत्र स्वरित विधानं करोति इत्येव एतत् सूत्रस्य मुख्यं प्रयोजनम् अत्र वर्तते। इत्थम् अत्र काशिकाकारः एवं रूपम् अत्र विचारितवान्। अधुना वयं भाष्यग्रन्थं पश्यामः। भाष्ये अत्र कीदृशः विचारः वर्तते। भाष्यकारः अत्र कथयति, पूर्वं वाक्यग्रन्थः वर्तते तिति प्रत्यय ग्रहणम्, अर्थात् तिद् विषये प्रत्ययस्य ग्रहणं करणीयम्, न तु आगमस्य। यद्यपि आगमः तित् भवत्येव नहीं, केवलम् आदेशः भवति। तित् इति आदेशस्य ग्रहणं न भवति, अपि तु प्रत्ययस्य ग्रहणं भवति। तो तिति प्रत्ययग्रहणं करणीयम्। किमर्थं प्रत्ययग्रहणं करणीयम्? इह मा भूत ऋत इद् धातोः। ऋत इद् धातोः, अत्र धातोः यः ऋत् तस्य इद् भवति। अत्र इति इति तत्र तकारस्य इति संज्ञा जायते, फलतः इत् इत्यपि तित् भवति। सोऽपि स्वरितः स्यात् न स्यात्, एतदर्थम् अत्र प्रत्ययग्रहणं करणीयम्। किरति गिरति इत्यादि। अत्र एतद्विषये अतीव शोभनं विचारं प्रस्तौति कैयटः। सः कथित तिता प्रत्यायितः संज्ञाधर्मेण संगी कथ्यते इत्यस्ति। अत्र तिद्व्यपदेशः आदेशस्य। तिता अर्थात् तकारसंज्ञकेन प्रत्यायितः संज्ञाधर्मेण संगी कथ्यते तेन इत्यस्ति तिद्व्यपदेशः आदेशस्यापि। यथा अचो यत् इति प्रत्ययस्य तिद्व्यपदेशः तथैव अत्र इत् इत्यस्यापि भवति। इति संज्ञा ही प्रत्यायकः एव व्यवस्थितस्य प्रवर्तते। अत्र इति संज्ञा ही प्रत्यायके एव व्यवस्थितस्य वर्तते। लोप विधान द्वारेण तस्य असत्वं प्रत्याये प्रतिपाद्यते। अर्थात यत् यस्य प्रत्ययः ज्ञानं भवति तस्य लोप विधान द्वारेण तस्य तित्वम् इति प्रतिपाद्यते। तेन एतस्य अर्थः भवति अजन्तात् धातोः यः प्रत्ययः स च तित् कार्यं लभते। अनेक प्रयोजन दर्शनाच्च अनुबन्धानां तकारः तत्काल ग्रहणार्थश्च स्यात् स्वरितार्थश्च स्यात् इति उभय प्रयोजनं तस्य भवति। यद्यपि प्रत्यया प्रत्यययोः प्रत्यये संप्रत्ययः इति परिभाषया अत्र प्रत्ययस्यैव ग्रहणं स्यात् अप्रत्ययस्य आदेशस्य ग्रहणं न स्यात् इति भवितुम् अर्हति। किन्तु अत्र कैयटः कथयति प्रत्यया प्रत्यययोः प्रत्यये संप्रत्ययः इति परिभाषा तु भाष्यकारवार्तिकाभ्यां न क्वचित् आश्रिता, तथा न भाष्यकारेण इयं परिभाषा कुत्रापि स्वमुखेन प्रतिपादिता नापि वार्तिकृता। एषा परिभाषा कुत्रापि स्मृता वर्तते। अनेन ज्ञायते इयं परिभाषा केवलं परंपरया श्रूयते इति अत्र कथयति।
एतद् विषये अग्रेपि तत्र उच्यते। अत्र नागेशः कथयति, अत्र नागेशः अनेक प्रयोजन दर्शनात् चानुबन्धानां तपरा तत्काल ग्रहणार्थश्च स्वरितार्थश्च एतस्य विषये अत्र नागेशः कथयति अनुबन्धानाम् अत्र यत् कथनं वर्तते अनेक प्रयोजन दर्शनात् चानुबन्धानाम् एतस्य अन्वयः कुत्र वर्तते? पूर्व वर्तते। पुनः कथयति वस्तुतः विधीयमानत्वेन तपरसूत्र प्रवृत्तौ फलाभावः। विधीयमानत्वेन यतोहि तपरसूत्रं यद् वर्तते तत् परिभाषासूत्रं वर्तते। विधीयमानत्वेन तस्य स्थितिर्नास्ति इति कृत्वा एवं ब्रवीति अत्र नागेशः। सः कथयति विधीयमानत्व तपरसूत्र प्रवृत्तौ फलाभावः, तत्र तस्य प्रवृत्तिर्न भवति, केवलं तस्य प्रवृत्तिः अत्र परिभाषात्वेन भवितुमर्हति। किन्तु तत् स्वरितम् इत्यस्य या प्रवृत्तिर्भवति स विधीयमानत्वेन भवति। अतः तेन सह संगति विधानम् उचितं नास्ति इति आशयः वर्तते नागेशग्रन्थस्य। अग्रे तावत् यत् उक्तं वर्तते कैयटेन भाष्यवार्तिकाराभ्यां न क्वचित् आश्रिता, तदा उच्यते एवं नास्ति, अंगस्य इति सूत्रे आश्रितत्वात् चिन्त्यमिदम्। अर्थात अंगस्य इति सूत्रे इयं परिभाषा स्मृता वर्तते। तर्हि कथम उक्तवान् कैयटः भाष्यवार्तिकाराभ्यां न क्वचित् आश्रिता? तदा अत्र नागेशः कथयति यद्वा न क्वापि लक्ष्य सिद्ध्यर्थम् आश्रिता इत्यर्थः। भवतु नाम तस्य पाठः क्वचित् स्यात्, किन्तु लक्ष्य सिद्ध्यर्थं तस्य उपन्यासः नास्ति भाष्यवार्तिकाभ्याम् इति तस्य तात्पर्यं वर्तते, वार्तिकाराभ्याम्। तो एवं यद्वा न क्वापि लक्ष्य सिद्ध्यर्थम् आश्रिता इत्यर्थः। तर्हि अंगस्य सूत्रे किं रूपेण निष्पत्ता वर्तते? अंगस्य इति सूत्रे तु तत्प्रत्याख्यानाय एकदेशिना उपन्यस्ता। अंगस्य इति सूत्रे तत्प्रत्याख्यानाय केनापि एकदेशिना सा स्मृता वर्तते, उपन्यस्ता स्थापिता, किन्तु सिद्धान्तिना सा न उक्ता वर्तते इति कृत्वा अत्र उभयोः अर्थात् कैयट नागेश ग्रन्थयोर् विरोधः नास्ति इति अत्र ज्ञायते। अस्तु तावत् अत्र यः विचारः पूर्वं समागतः आसीत् भाष्यवार्तिकयोः मध्ये यत् तिथि प्रत्ययग्रहणं करणीयं वा न वा करणीयं, तदा उच्यते करणीयम्, अन्यथा ऋत इत्यत्रापि अत्र स्वरितत्वं स्यात्। किरत् इति की घटकः इकारः स्वरितः स्यात्, तत्तर्हि वक्तव्यम्, उच्यते नैव वक्तव्यम्। तर्हि किं करणीयम्? उच्यते नैष तकारः, अत्र तकारः नास्ति, तर्हि किं वर्तते? सः दकारः वर्तते। अत्र तित् स्वरितम् इत्यत्र तिद् स्वरितमेव वर्तते। दकारस्य चर्त्वात् अत्र तकारः भवति, तेन तित् स्वरितम् इति स्वरूपं जायते। तत्र प्रश्नः भवति, यदि दकारः आन्तर्यतः दीर्घस्य दीर्घः प्राप्नोति, अत्र यदि दकारः अत्र ऋत इद् धातोः अत्र उच्यते, ऋत इद् धातोः इत्यत्र यः इत् वर्तते अत्र तित् स्वरितमेव नास्ति, क्षम्यताम्, तित् ऋत इद् धातोः अत्र इति यः तकारः स तकारः नास्ति, दकारः नास्ति, दकारः तत्र वर्तते। यदि दकारः आन्तर्यतः दीर्घस्य दीर्घः प्राप्नोति तदा उच्यते अयं दोषः न भवितुमर्हति। कथं? तत्र एका परिभाषा वर्तते, भाव्यमानेन सवर्णानां ग्रहणं न इत्येवं न भविष्यति। यतोहि भाव्यमानानां विधीयमानानां भाव्यमानेन विधीयमानेन सवर्णानां ग्रहणं न भवति
अत्र रित इद् धातु अत्र इद् विधीयमानं वर्तते, तेन उच्चरितस्यैव ग्रहणं भवति। उच्चरितेन प्रत्यायितस्य ग्रहणं न भवितुमर्हे। सवर्णानां तत्र आकलनात् भाव्यमाने सवर्णानां ग्रहणं न भवति, भाव्यमानेन सवर्णानां ग्रहणं न भवति इति परिभाषया। भाष्यकारः कथयति यदि भाव्यमानेन सवर्णानां ग्रहणं न इत्युच्यते तर्हि अदसोसेर्धातु दोमः अमुभ्याम् अत्र न प्राप्नोति। तदा उच्यते एवं तर्हि आचार्य प्रवृत्तिर्ज्ञापयति भवत्युकारेण भाव्यमानेन सवर्णानां ग्रहणम्। यत्र उकारः भवति स सवर्णग्राहकः भवति भाव्यमानोऽपि। अतएव अत्र परिभाषा सिद्धा भवति अनेन। भाव्यमानोऽपि उकारः सवर्णान् गृह्णाति इति एका परिभाषा अत्र सिद्धा भवति। अतएव भाष्यकारः कथयति भवत्युकारेण भाव्यमानेन सवर्णानां ग्रहणम्। अत्र किम् अत्र प्रमाणं वर्तते? तदा अत्र भाष्यकारः कथयति यदयं दिव उत इत उकारं तपरं करोति। उकारस्य अत्र दिव उत इति उकारस्य तपरकरणात् एतत् सिद्ध्यति। एतद् विषये अत्र नागेशः कथयति एतद् भाष्य विरोधात् एतत्तपरकरण सामर्थ्यादेव द्युभ्याम् इत्यादौ भावि दीर्घ व्यावृत्तिः भवति इति संप्रसारण संज्ञा सूत्रस्य कैयटादयः चिन्त्या एव अत्र तत्र विषये कथयति। अत्र ज्ञापिते चारितार्थ्यं तु द्युभ्याम् इत्यादौ ऊठः ह्रस्व प्रवृत्त्या बोध्यम्। यदि तु छोषूडं नासिके इति सूत्रे किंगिति इत्यनुवृत्ति पक्षे तत्र ऊठे ऊठ एव दुर्लभा तदा ऋत उत इति तपरत्वं ज्ञापकं बोध्यं। तच्च ऋकाराकारयोः स्थाने आन्तर्यात् प्राप्त दीर्घ व्यावृत्त्यर्थम् अत्र भवति। क्वचिद् भाष्येऽपि तथैव पाठः अदसोसे इत्यत्र समाहारद्वन्द्व निर्देशः इति तु दिव उति सूत्रे दूषितम् अस्माभिः एवं रूपेण अत्र विचारं स्वीयं प्रकटितवान् नागेशः। तर्हि एतदर्थमेव तर्हि प्रत्ययग्रहणं कर्तव्यम् अत्र मा भूत्। तदा उच्यते नैष तकारः। कः तर्हि तत्रापि तकारः वर्तते। यदि तकारः न ज्ञापकं भवति कथं ज्ञापकं स्यात्। एवं तर्हि तपरस्तत्कालस्य इति दकारोऽपि चर्तुभूतो निर्दिश्यते। अर्थात तपरः इत्यत्र अत्र तकारद्वयम् इत्युच्यते। तेन तकारे दकारोऽपि गृहीतः वर्तते इति तात्पर्यं वर्तते अत्र। अतएव उच्यते अत्र यस्तपरस्तत्कालस्य इति सूत्रे दकारोऽपि चर्तुभूतः निर्दिश्यते। तदा उच्यते यद्येवं चर्त्वस्य असिद्धत्वात् हसिच इत्युक्तं प्राप्नोति। तदा उच्यते सौत्रः निर्देशः। सौत्रः निर्देशः वर्तते। अनेन तस्य समाधानं तथा विहितं भगवता भाष्यकारेण। पुनः भगवान् भाष्यकारः अथवेत्यादिना कथयति असंहितया निर्देशः करिष्यते। अर्थात् संहिता निर्देशः न क्रियते, असंहितया निर्देशः करिष्यते। अणुदिस् सवर्णस्य चा प्रत्ययः तपरस्तत्कालस्य एवं रूपेण तेन तकारद्वयस्य अत्र स्वरूपम् आयाति। फलतः एकः तकारः तकारोऽपि तत्र यथा तः परः यस्मात् एवं दः परः यस्मात् यथा तात परः तपरः तथैव दात् परः तत्र दपरः तपरः दपरः उभयोः अत्र ग्रहणं तेन रूपेण कर्तुं शक्यते। उभावपि तत्कालबोधकौ। अनया रीत्या एतस्य समाधानम् अत्र भगवता भाष्यकारेण विहितं। इत्थं तित्स्वरितम् इत्यत्र या तत्र एवं निर्देशः सम्पद्यते यत् तपरस्तत्कालस्य सूत्रेऽपि तकारस्य तत्र प्रश्लेषः करणीयः। अत्र तित्स्वरितम् इत्यत्र तकारः एव वर्तते। तत्र तकारस्य यत्र इति संज्ञा तस्य प्रत्ययस्य केवलं ग्रहणं भविष्यति। यत्र दकारस्य इति संज्ञा वर्तते अथवा तकारस्य इति संज्ञा वर्तते प्रत्ययभिन्नस्य तस्य ग्रहणं तत्र
किं नाम तत्तिस्वरितमिति सूत्रेण तस्य न भवति अपितु तपरस्तत्काले इति सूत्रेण तेषां ग्रहणं भवितुम् अर्हति। एतद्विषये दकारोपीति इति प्रतीकमादाय अत्र कैयटः किञ्चित् व्याख्याति। नन्वेवं सति तपरस्तत्कालस्य इत्यत्र पंचमी समासस्य आश्रयणात् हृदोरप इत्यत्र उकारस्य दपरत्वात् भिन्नकालस्य ग्रहणस्य अप्रसंगः स्यात्। एवं तर्हि थकारस्य स्थाने जस्त्वं कृत्वा निर्देशः हृदोरप इति करिष्यते। जस्त्वस्य पूर्वात्रा सिद्ध्यम् इत्यत्र इति असिद्धत्वात् दपरत्वाभावः इति वक्तुं शक्यते। अन्यत्रापि भाष्ये यदुक्तं नैष तकारः कस्तर्हि दकारः इति तस्यापि अस्य जस्त्वेन यो दकारः स विज्ञेयः एवं रूपेण विचारः अत्र कैयटेन विहितः। इत्थम् एतस्य सूत्रस्य अपि विचारः सम्पद्यते। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।